सहस्रपात् भूमिस्फुतौर्त्वा चतिष्ठदशाङ्गुलं विषयवेदकं सर्वं यद्भूतमेच्छ भव्यम् उतामृतवस्य ईशानः यदन्नेनातिरोहति एतानावस्य महिमा अतो जायाकुच्चपुरुषः पादो शिवा भवात्मनः ततो विष्णुचक्रामतु शासनानसने अभि तस्माद्विराडजायिता विराजोदिपुरुषः स जातो अचरिच्यता क्रमकृतः तेन देवायन्ता साज्याशचे तस्माज्जज्ञा सर्वतः अच सामान्य जज्ञिरे चन्दांसु जज्ञिरे तस्मात् यजुस्तस्मात् जायिता तस्मात् जायन्ता एके चोभया ततः गावः जज्ञिरे तस्मात् जाता जावयः यत्पुरुषं व्यततः कदिदाव्यकल्पयन् मुखं किमस्य कौ बाहुः कौ रूपादा उच्यते ब्राह्मणो सुखमासीत् बाहुराजन्यकृतः तदस्य यद्वैश्यः पज्जाकं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत इन्द्रच्चाग्निच्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं श्रीविष्णोर्जो समवर्तता श्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसः परस्तात् प्रजापुच्छति गर्भयन्तः अजायमानो बहुधा विजायते तस्य धीरात् पर्यानीयन्ति योनिः मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्च ब्रह्मये अचं ब्रह्मं जनयन्तः देवाग्रे ततद्ब्रुवन् यस्वैवं ब्राह्मणो विज्ञात् तस्य देवा सन्वसे हीच्यते लक्ष्मीच पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनुष्याणाम् अमं मनुष्याणां सर्वं मनुष्याणाम् ओं तत्सम्योरावृणीमहे घातुं यज्ञाय घातुं यज्ञपते देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगाति भेषजं शरणोऽस्तुद्विपदे सञ्चतुष्पदे ओं शान्ति शान्ति शान्तिः वयं लक्ष्मीं जातवेदमावः कामावः जातवेदलक्ष्मीमनभाविनीं यस्यामिरण्यविन्देङ्गामस्वं पुरुषानहम् अश्वपूर्वामृतमज्जामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मादेवी सुतां पुस्तुण्डु कांसोस्वितामिरण्य प्राकाराम् आर्द्राञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मेस्तां पद्मान्नान्तामुपक्वये श्रियं चन्द्रां प्रभासां यस्सा जनन्ति शुम्लकदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीमेन स्यतां त्वाम्ने आदित्यवर्णे तपसोति जातो वनस्पतिस्थो वृक्षोदबिल्वः तस्य फलानि तपसानुजन्तु मायान्तरायाच्च बाह्याः लक्ष्मीः उपैतु मां देवसखकीर्तिच्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमुद्दिददातु मे क्षिप्तिभाषामलां ज्येष्ठा लक्ष्मीर्नाशयाम्यहम् अबोधिमसमुद्दिञ्च सर्वान् नृतु मे गृहात् गन्धद्वारां विरादर्श्यामि क्षिपिष्टाङ्कर्षणीम् ईश्वरीकं सर्वभूतानां तामिवोपक्वये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु नसक्काममाकोतिं वाच सत्यमसीमहि पशूनागुन्नस्य मयि श्रीश्रीतामसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं भासमे कुले मातरं पद्ममालिनी